शुक्लां भरतरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत्सर्वविघ्नोपशान्तये यश्चिरतभक्तारपारिसतपरसतं विघ्नं निघ्नन्ति सततं विश्वक्षेणं तमाश्रये व्यासं वसिष्ठनप्तारं शक्तिपौत्रमकल्मषं परासरात्मजम्बन्ते सुखतातं तपोनितिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्यै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायनौ वाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिस्थिरसान्तनवं पुनरेवाव्यभाषता युधिस्थिरौ वाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमच्छन्त प्राप्नुयुर्मान वा शुभं को धर्म सर्वधर्माणां भवन्तः परमो मतः किं च पन्मुच्यते चन्दुर्जन्मसंसारभन्तनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषसतोथितः तमेव चार्चय नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नम सञ्चयजमानस्यमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकादक्षं स्तु सर्वदुःखाखितोद्भवेत् ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यत्पत्या पुण्डरीकाक्षं स्तै रच्यन्द्रच्छदा परमं यो महत्ते च परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यपरायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवदं देवदानां च भूतानं यव्यप्ता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नामसहस्रं मे शृणु पापयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिपरिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप्रता देवो भगवान् देवकीसुतः अमृतां शूद्भवो बीजं शक्तिर्देवकीनन्दनः तृसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यां नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतां शूद्भवो भानुरिति देवकीनन्दनसृष्टेति शक्तिः उद्भवलः देव इति परमो मन्त्रः शङ्कभृन्दकी चक्रीति कीलकम् शाङ्कधन्वा गतादर इति रताङ्गपाणि रक्षोप्य इति नेत्रं त्रिसामासामगस्सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतु सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम विनियोगः ध्यानम् शिरोधन्वत् प्रते चुचिमणि विलसत् सैकते मौक्तिकानां माला क्लुप्तानिबैर्मैरब्रैरदब्रैरुपरि मौक्तिका विरजितैर्मुक्तवीयूषवर्षैः आनन्दीनपुनीया तलिनलिनकदा शङ्कपानिर्मुकुन्दः भूपादौ यस्य नापिर्वियत च नेत्रे कर्णावाशा वाशात्यौर्मुखमपि तह नोर्यस्य वास्तेयमप्तिः अन्तस्थं यस्य विश्वं सुरनरगगोबोधिगन्धर्वदैत्यैः चित्रं रं, रं रं यते तं त्रिपुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजकशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्यो भेदं पुण्डरीकायताक्षं विष्णुं मन्दे सर्वलोकैकनाथम् नमः समस्तभूतानामादिभूताय भूकृते अनेकरूपरूपाय विष्णवे प्रभ विष्णवे ससङ्खचक्रं चकिरीटकुण्डलं सपीतवस्त्रं सरसीरुरेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेम सिंहासनोपरि आसीनमं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी रुक्मिणीसत्यभामाप्यां सहितं कृष्णमाश्रये ॐ विश्वं विष्णुर्वषत्कारो भूतभव्यभवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम्नीता प्रदानपुरुषेश्वरः नारसिंहवपुषीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्तानुर्भूतादिर्निधिरव्ययः शम्भवो भावनो भर्ता प्रभवप्रभुरीश्वरः स्वयम्बुशम्भुरादित्यपुष्कराक्षो महास्वनः अनादिनिदनोधाता विदातादातुरुत्तमः अप्रमेयो ऋषिकेशपद्मनागोऽमरप्रभुः विश्वकर्मा मनुस्वस्तवीरो ध्रुवः अग्राय्य शाश्वतकृष्णो लोहिताक्षप्रतर्दनः प्रभूत श्रीकृद्दामपवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे दन्विमेधाविक्रमक्रमः अनुत्तमो दुरादर्श सुरेश शरणं शर्म विश्वरेता प्रजा भवः अहसंवत्सरो व्यालप्रत्ययश्वदर्शनः अजशर्वेश्वरसिद्धसिद्धिशर्वादिरच्युतः प्रशाकपीर अभियत्मा शत्व योगे विनिष्प्रतः वशोर वशो मनः सत्य समात्मा समितस समा हर अमोग पुंडरी काक्षो वृक्षकर्मा वृक्षाकृति ही रुद्रो बहु शिरा बहुर विश्व योनि सुचिष्प्रवाह हर सर्वग सर्वविद्वानो विश्वक्सेनो जनार्दनः वेदो वेदविदं यङ्गो वेदाङ्गो वेदवित्कविः लोगात्यक्ष सुराध्यक्षो धर्मात्यक्ष कृताकृतः चतुरात्मा चतुर्व्या चतुर्व्यूहश्चतुर्धंशतुर्भुजः प्राजिष्णोर्भोजनं भोक्तात् सहिष्णोर्जगदादिजः अणगो विजयो जेत विश्व विश्वयो निपुनर्वसुः उपेन्द्रो वामनकांसु अमोघ शुचिरुचिदः अतीन्द्र शङ्करसर्गो धृतामा निय निय नियमो यमः वेद्यो वैद्य सदा योगी वीराह माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाधुतिः अनिर्देश्यवपु श्रीमान् अमेयात्मा महादृदध महेश्वाशो महेभर्धा श्रीनिवासतां गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदाम्पतिः मरिचिर्दमनोहंस सुपर्नोगु भुजगौतमः हिरण्यनाभसुतपद्मनाभप्रजापतिः अमृत्युः सर्वदृसिंहसन्दात्सन्धिमान् श्रितः अजो दुर्मस्थ विस्कृतात्मा सुरारिः गुरुगुरुतमो दाम सत्यसत्यपराक्रमः निमिषो निमिषष्टृग्विवाचस्पतिरुदारधिः अग्रणी ग्रामनि श्रीमान्यायो समीरणः निवृतात्मा समृदः सम्भ्रमर्दनः अहस्संवर्त गो वहिनिरनिलो धरीधरः सुप्रसादप्रसन्नात्मा विश्वदृग्विश्वभुः सत्कर्ता सत्कृतः साधुर्जहनुर्नारायणो नरः असंज्ञेयो प्रमेयात्मा विशिष्टशिष्टकृचुषिः सिद्धार्थसिद्धसङ्कल्पस्सिद्धितःसिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषभर्वा वृषोदरः वर्धनो वर्धमानाश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाक्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपसि विविष्टप्रगासनः ओजस्त्यजो प्रदापनः रुद्रस्पष्ट ्राक्षरो मन्त्रश्चन्द्रां सुरभास्करद्युधिः अमृतां शुद्भवो भानुःस बिन्दुः सुरेश्वरः औषधं जगदस्येदुःसत्यधर्मपराक्रमः भूतभव्यपवन्नादपवनपावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृत् युगावर्तो नैकमायो महासनः अदृश्योव्यक्तरूपश्च सहस्रजितनन्दजित इष्टो विशिष्टस्य शिष्टेष्टशिखण्डीनहुशो वृषः क्रोधः क्रोधकृद्कर्ता विश्वबाहुर्महीधरः अच्युदप्रदितप्राणप्राणदो वासवानुजः अपां निधिरदिष्टानमप्रमत्त प्रदिष्टितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्थार्नस्थारस्सूरस्सौरिर्जनेश्वरः अनुगुलस्सदावर्तः पद्मीपे पद्मनाभो भोऽरविन्दाक्ष पद्मगर्भशरीरभृद् महर्धिर्वृद्धो वृद्धात्मा महाक्षो महाक्षोगरुडत्वजः अटुलशर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः विक्षरोहितो मार्गो हेदुर्धामोदरसाहः महीधरो महाभागो वेगवानमिदासनः उद्भवः शोभनो देव श्रीगर्पः करणं कारणं कर्ता विकर्ता कहनो गुहः व्यवसायो व्यवस्थानसंस्थानस्थानदो ध्रुवः परतिस्पर्मस्पष्टपुष्टस् सुभेक्षणः रामो विरामो विरदो मार्गो नेयोनयोनयः वीरशक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुष हिरण्यगर्भ हिरण्यगर्भशत्रुञ्जो व्याप्तो वायुरदुक्षजः ऋतु सुदर्शनकाले परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारक्स्तावरक्स्तानुः प्रमाणं बीजमव्ययम् अर्तो नर्तो महाकोशो महाभोगो महाधनः अरिर् अनिर्भिन्नस्तविष्टोभूर्धर्मयूपो महामकः नक्षत्रनेभिर्नक्षत्री क्षमः क्षामसमीहनः यज्ञ इज्यो महेज्यश्च क्रतुसत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवृत सुमुख सूक्ष्म सुघोष सुहद सुहृत् मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापन स्ववशो व्यापि नैकात्मा नैकर्मकृत् नाएका वत्सरो वत्स लो वत्सी कृद्धर्मी सदसक्षरमक्षरम् अविज्ञा सहस्रांशुः कृतलक्षणः गभस्ति सत्त्वस्थसिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देव मृद्गुरुः उत्तरो गोप्यतिर्गोप्ता ज्ञानगम्यपुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतमः विनयोजय सत्यसन्तः दाशार्हशाश्वः जीवो विनयिता साक्षि मुकुन्दोमितविक्रमःन्तात्मा महोदतिवाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मात्रिविक्रमः महर्षिः कपिलाचार्य कृतज्ञो मेदिनी पतिः त्रिपदस्रदशाध्यक्षः महाशृङ्गकृतान्तकृत् महाबराहो गोविन्द सुषेणकी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः स्वाङ्गोचितकृष्णः दृढक् संकर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भगः भगवान नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः द्रविणप्रदः

श्रीध श्रीस श्रीनिवास श्रीनिधि श्रीविभावणग श्रीधर श्रीधर श्रेय श्रीमान् लोकत्रयाश्रयग स्वख स्वग सदानन्दो नन्दिर्ज्योतिर्गणेश्वरग विजितात्मा विधेयात्मा उदिन सत्कीर्तिछिन्नसंशयग उदिनः सर्वदुःखूरणस्साश्वत स्थिरग भूषयो भूषणो भूतिर्विशोगशोगणासनग अर्चिस्मर्चिध कुंभोंसुदात्मा विशोधन अद्ध प्रतिरत प्रत्युम विध विक्रम काीर सौरी सूरजेश्वर ऋलोकात्म त्रिलोकेश त्रिलो केशिखा हरि कामदेव काम बामी कांतृता कमक अनीर्देश वपुरुर्वीरो नंदो धनंजय ब्रह्मण्यो ब्रह्म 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 विवर्धनग ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियक महाक्रमो महाकर्म महातेजा महोरघ महाकृतुर् महायज्वा महायज्ञो महाहविः सवस्तवप्रियस्तोत्रं सुधिस्तोतारणप्रियः पूर्णपूरयिता पुण्यपुण्यकीर्तिरणमयः मनो जवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुवसुमणाहविः

लोक बंधुर्लोकनाथो माधवो भक्तवत्सलः स्वर्णवर्णो हेमांगो वरांग चंदनांगति वीरभावि समस्तुन्यो कृता सूरसलच्छलः अमानी माण दो मान्यो लोक स्वामी त्रिलोक धृत्ते सुमेधा मेध जो धन्य सत्य धरा धरग तेजो वृषो दुधिधर सर्वस्त्रं प्रधाम वरग प्रग्रहो नेग्रहो व्यग्रो ने नैक ने श्रृंगो गता व्रजग चुर्मूति चुर्बा चुर्भ्युगुर्गति चुरात्मा चुर्भवुर्तृतात्मा दुर्लभो दुर्को दुर्क दुरावासो दुरा शुभांग लोकसारंकुस्तुवर्तन इंद्रकर्मा महाकर्मा उभवर सुंदोर रननाभ सुचन अर्को वाने श्रृंगिजयी

వస్త సానుకూన సహసాక్షి సబ్దజిబ్బ సప్త సప్తవాహన అమృతి నరగోషిందయృభయన అనుర్ష్ణుల గుణ ప్రతిన్ అతృదస్వస్థ నిశ్వాస ప్రాపం

अनन्दहुदौ भुक्ता सुगन्धो नैक नोषः अनिर्विन्नौ सम सदा लोगा मशुलोगाधिष्ठानमत्बुधः सनासनकिलकभिरव्ययः स्वस्ति दस्वस्ति ह्रिस्वस्ति स्वस्ति भुक्स्वस्ति दक्षिणः अरत्रकुण्डली चक्रिविक्रमयुजितसासनः सप्ताधिकसप्त शर्भरीकरिः अक्रूरर्पेशलो दक्षो दक्षिणदक्षिणाम्बरः विद्पत्तमो वीलवयपुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुष्पर् दुष्पन्ननासनः दुष्पन वीरहारक्षनो सन्धो जीवनपर्यवस्थितगम् अनन्तरूपो नन्दोस्ति जिदमन्युर्भयामयः सदुराश्रं कबिरात्मा विदिशोव्याधिशोऽ दिशः अनाधिर्भूर्भु लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन, जन जन्मादिर्भीमो भीमपराक्रमः आधारनिलयोधाता पुष्पहासप्रजागरः ऊर्ध्वकसत्पदाचारप्राणदप्रणवणः प्रमाणं प्राणनिलय प्राणप्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्मृत्युजरादिगः भूर्भुवस्वस्थरुस्तारः सविता प्रपितामगः எஞ்ஞயபோ யஞ் வாஹன யஞ யு யஞ்சாத்தன யஞாந்தம் அண்ணமத்மயோனி ஜாத்தோ வைக்காமந்த சஷ்டிஷ்பாபநிச்சிரிஷாங்கதர்தி ரோப்பயிரகாயுகாயுத ஓம் நம ವನಮಳಿ ಗದೀಶಾಂಗಿ ಶಂಗೀಚಕ್ರೀ ಚಣಂದಗಿ ಶ್ರೀಮನಾರಾಯಣೋ ವಿಷ್ಣುರ್ವಾಸು ದೇವಿಕ್ಷ ವನಮಳಿ ಗದೀಶಾಂಗಿ ಚಂಗೀಚಕ್ರೀ ಚಣಂದಗೀ ಶ್ರೀಮಾರಾಯಣೋ ವಿಷ್ಣುರ್ವಾಸು ದೇವಿಕ್ಷ ವನಮೀ ಗದೀಶಾಂಗಿ ಚಂಗೀಚಕ್ರೀ ಚಣಂದಗೀ ಶ್ರೀಮಾರಾಯಣೋ ವಿಷ್ಣುರ್ವಾಸು ದೇವಿಕ್ಷೀವಾಸು ದೇವೇವೋಭಿರಕ್ಷ ಓಂ ನಮ इति तं कीर्तनीयस्य केशवस्य महात्मनः नामनाम सहस्रं दिव्याना मचेषेण प्रकीर्तितम यइदं श्रुणीय नित्यं यस्या वीपरिकीर्तयेत् नाशुभं प्राप्नियत किंचिद सोमुत्रे गचमानवः वेदांदगो ब्राह्मणस्य क्षत्रियो विजयि भवेत वैश्यो धनसमृद्धस्य सूत्र सुखमवाप्नियत धर्मादि प्राप्नियत धर्मं अर्थादि चार्तमआपनियत

रोगार्थो मुच्यते रोगात् मुच्येद रोगाद्बद्धो मुच्चेदबन्धनात् मुच्येद मुच्चेदापन्नापदः दुर्गान् इति तरत्याशु पुरुषपुरुषोत्तमं सुवन्नामसहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मत्य वासुदेवपरायणः सर्वपावविशुद्धात्मा याति ब्रह्मसनातनं न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्ममृत्युजरा व्याधिभयं नैवोपजायते इम श्रद्धा भक्ति समन्वित युज्येता सुखक्षा श्रीधृतिशति कीर्ति नग्रोद नलो भूनासुभामतिवतीपुण्या दिवस संाक्त नक्षत्रीशोर्मगो दसुदेव मित्रुदात्म ससुरासुर ग्शोरकक्षसम जगतम से तेदम कृष्ण कृष्णस्य ससराचरं इंद्रिया मनोबुद्धि तेजो बल क्षेत्रं वासुदेवात्म क्या क्षेत्र क्षेत्र प्रथम परिकलते आचार प्रभु धर्मो धर्मस्य से

ிப்பமநோத்தனுதாவனாச்சோமா சகோமி சோக மு सोहमेकेन श्लोकेन वासिदम्बुवनत्रयं सर्वभूदनि वासोऽसि वासुस्तु ते श्रीवासुदेव नमोऽस्तुत ओं नमः इति पार्वती उवाच केनोपायेन लघुना नाम सकर्षकं पठ्यते पण्डितै नित्यं श्रोतुमिच्छाम्यकं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मणोरमे सहर्षणाम दत्तुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहर्षणाम दत्तुल्यं वरानने श्रीराम राम रामेति रमे रामे मणोरमे सकृष्ण दत्तुल्यं रामनाम वरानने श्रीरामनाम वरान न ॐ नमः ब्रह्मवाच नमोस्तु नन्ताय सगश मुत्तये सदश पादाक्षिरोर्वागवे सगशनाम ने पुरुसाय शास्त्रते कोटि युधारिने नमः सगश कोटि युधारिने नमः पूर्णमयिति संजय उवाच यत्र योगेश्वर कृष्णक यत्र पातो धनुर्धरक तत्र तिर्म श्री विजयो भूदिहि अनन्या चिंतयन्तो मां ये जना पर्युपासते तेसाम नित्या योगक्षेमं भगाम यगं परित्रानाय साधुना विनासाय चदुष्कृताम धर्म संस्थापनाथाय संभवामी युगे युगे आर्ता विसन्नासि दिलाच भीता गोरे नारायण सप्तमात्रं विमुक्त भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मनावा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि ओम तत्सत् इति श्री महाभारते सदसदश्रिकायां संहितायां वैयासिक्या मानुशासनिक पर्वणि श्री भीष्म युधिष्ठिर संवादे श्री विष्णु सहस्रनाम स्तोत्रं संपूर्णम्